వ్లాగ్స్. ఈరోజు అయితే గణపతి అయితే దేనికి పోతున్నాం అండ్ వెళ్దాం. చలో గైస్, ఇంకా ఇప్పుడైతే పోతున్నాం. చలో, గ్యాంగ్ అయితే ఉన్నది వెనకాల మాల. మనమైతే దూరం వచ్చి మాట్లాడుతున్నాం, ఎందుకంటే ఆడ ఫుల్ బిజీ అనమాట, క్రౌడ్ ఉందన్నమాట అందుకే. చలో గైస్, మంచి గణపతి అనమాట, వెళ్ళిపోదాం. అండ్ షెడ్ బ్యాక్ సైడ్లో కనిపిస్తుంది అదే. అండ్ చలో గైస్, అక్కడైతే షెడ్లో అయితే కలుద్దాం. హాయ్ గైస్, మీకు చెప్పినట్లే గణపతి అయితే ఇదన్నమాట. బ్రౌన్ కలర్ సూపర్ ఉన్నాయి గైస్. అండ్ మీరైతే లైక్ చేయండి, కామెంట్ చేసి సబ్స్క్రైబ్ చేయండి. అండ్ ఇప్పుడైతే పైసలు ఇస్తున్నాం అనమాట గైస్. ఇంకా మిగతా వీడియో అయితే చూసేయండి. लाल गणेश मंडल के गणपति बप्पा, लाल गणेश मंडल के गणपती बाप्पा, गणपती बाप्पा. दैवताय गणाध्यक्षाय धीमहि, गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि, गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि, एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि, गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि, गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि, गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि, गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि, एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि, गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि, गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि, गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि, गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि, एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि, गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि, गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि, गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि, गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि, एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि, गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि, गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि, गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि, गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि, एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि, गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि, गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि, गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि, गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि, एकदन्ताय वक्रतुण्डाय गौरी।